अथ लक्ष्मी अभिषेकः। पुष्पेणाच्छाद्य महालक्ष्मी नमो नमः। ॐ हिरण्यवर्णां सुवर्णसहस्रां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह तामयावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यपिण्डेयं गामश्वं पुरुषाणाम् अश्वपूर्वां प्रथमद्याम् हस्तिनादप्रमोदिनीं श्रियं देवीमुपमये श्रीमा देवी जुषताम् तां शोषितां हिरण्यप्राकारां मात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मेष्ठां पद्मवर्णां तामिहोपह्वये श्रियाम् चन्द्राप्रभाषां विश्वाज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणोमि। आदित्यवर्णे तमजोऽधिजातो वनस्पतिस्तव वृक्षोऽत्र बिल्वः तस्य फलानि तपसा ज्वलन्तु मायान्तरायाश्च वैयालक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिनाशः प्रादुर्भूतोऽसु राष्ट्रेऽस्मिन् कीर्तिं ददातु मे। क्षुद्रिवासाबलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुजैगृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियाम् मनसः काममागोतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीः शयामिषः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु सिद्धानि चिकलीतामसमिघे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं गन्धां हिरण्मयीं लक्ष्मीं जातवेदो महावह आर्द्रां हिरण्मयीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यप्रभूतं गावो दास्योऽस्मान् पुरुषाणां यः भूत्वा जुहूयादाज्यमन्वः सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्।